Radhe Krishna. Om Shri Gurubhyo Namaha. Sriman Narayaneeyam, Dashakam number 87. Kuchelopakhyana. Tune Moksha. कुचेलनामा भवतः सतीत्यतां गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तदैव नोचित्तजयं समेयुषी कदाचिदूषे पदवृत्तिलब्धये रमापतिः किं न सखा निषेव्यते इतीरितोऽयं प्रियया क्षुतार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन् पडान्ते पृथुकानुपायनं गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैव्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवाय निर्वृतिं तवादिसम्भावनया तु किं पुनः प्रभूजितं तं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्तनार्थं कुरुदारचोदितैः अपर्तु वर्षं तदमर्षिकानने त्रबाजुजोऽस्मात् पृथुकं बलादत प्रगृह्य मुष्टौ सुकृताशिते त्वया कृतं कृतं नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोदते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बदाबरेद्युद्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाचिष्य मदास्य तच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नदीः पुनः क्रमादपश्यन् मणिदीप्रमालयं किं मार्गविभ्रंश इति भ्रमन् गृहं प्रविष्टः स ददर्श वल्लभां सखीपरीतामणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान्। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। राधेकृष्ण।